ॐ बुधारिष्टे तु सम्प्राप्ते बुधपूजाञ्च कारयेत्। बुधध्यानं प्रवक्ष्यामि बुद्धिपीडोपशान्तये। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। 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 ॐ
सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि
तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ
सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि
तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ
सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि
तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ
सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि
तन्नः सौम्यः प्रचोदयात्। ॐ सोमपुत्राय विद्महे महाप्रज्ञाय धीमहि तन्नः सौम्यः प्रचोदयात्।